प्रधानमंत्री नरेंद्र मोदी अद्य मध्याह्ने दृश्य श्रव्य तंत्रप्रणालिकया विकसित भारत संकल्प यात्रायाः लाभार्थिभिः समं संवादं समाचरेत्। कार्यक्रमे देशस्य सहस्राधिक लाभार्थिनः सम्मिलिताः भवेयुः। रक्षामंत्री राजनाथ सिंहः अद्य जम्मू यात्रायां भवेत्। सीमावर्तिषु जनपदेषु सद्यः दुरापादितानि आतंकवाद्याक्रमणानि आलक्ष्य सुरक्षास्थितेः कुर्यात् समीक्षाम्। डीपफेक इति प्रकरणे समेधमाना चिन्ता। प्रशासनेन सामाजिकसञ्जालपटलेभ्यः सूचना प्रौद्योगिक्याः नियमानां पालनपरः परामर्शः प्रदत्तः अस्ति। रेल विभागे भूमिस्थाने आजीविका प्रदान प्रकरणे प्रवर्तन निदेशालयः अद्य बिहारस्य पूर्व मुख्यमन्त्रिणं लालू प्रसाद यादवं समाहूतवान्। धनाशोधन निरोधाधिनियमस्य अन्तर्गतं तदीयं वक्तव्यं पञ्जीकर्तुं प्रवर्तन निदेशालयेन लालू प्रसाद यादवः समाहूतः। उत्तरभारते वर्धमानः शीतप्रकोपः दिल्ल्यां तन्निकटवर्तिषु क्षेत्रेषु च दृश्यता अतीव न्यूनता। रूस देशस्य यात्रायां गतः विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य मॉस्को नगरे स्वीयं रूस समकक्षं मेलिष्यति। नेतृद्वयमध्ये यूक्रेन संकटम्, अफगानिस्तान इस्राएल हमास संघर्षम् आलक्ष्य चर्चायाः संभावना। अपि च भारत दक्षिणाफ्रीका दलयोः मध्ये सेञ्चुरियन क्रीडाङ्गणे अनुवर्तमानायाः प्रथम क्रिकेट निकषस्पर्धायाः अद्य द्वितीयं दिनम्। 8,200 धावनाङ्कैः अग्रे क्रीडिष्यति भारतम्। प्रथमे दिने भारतस्य 8 क्रीडकाः क्रीडातः बहिः भूताः। अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। अथ वार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य दृश्य श्रव्य माध्यमेन विकसित भारत संकल्प यात्रायाः लाभार्थिभिः सह संवादं कुर्यात्। एतस्मिन् अवसरे प्रधानमंत्री कार्यक्रमे उपस्थितान् लोकान् अपि संबोधयेत्। समग्र देशात् विकसित भारत संकल्प यात्रायाः सहस्राधिकाः लाभार्थिनः अत्र कार्यक्रमे सम्मिलिताः भवेयुः। ऐषमः नवंबर मासस्य 15 दिनाङ्के एव विकसित भारत संकल्प यात्रायाः आरम्भः जातः आसीत्। यात्रा लाभार्थिभिः सह प्रधानमंत्री सततं वार्तालापं कुर्वन् अस्ति। इतः पूर्वमपि प्रधानमंत्री त्रिवारं वीडियो कॉन्फ्रेंस इति दृश्यश्रव्य माध्यमेन लाभार्थिभिः सह संवादं कृतवान् इति। यात्रा माध्यमेन प्रशासनस्य योजनानां लाभः समयबद्धरीत्या लक्षितान् लाभार्थिनः यावत् प्रापणस्य कार्यं क्रियमाणम् अस्ति। प्रधानमंत्री नरेंद्र मोदी सऊदी अरेबिया इत्यस्य क्राउन प्रिंस मोहम्मद बिन सलमान इत्यनेन सह दूरभाषिकं संवादं कृतवान्। उभयोः नेत्रोः मिथः विहितायां वार्तायां विभिन्नेषु प्रकरणेषु विचारः विमर्शः च अभवत्। संवादक्रमे नेतारौ भारत सऊदी अरेबिया देशयोः मिथः भविष्यकालिकीं रणनीतिपरां सहभागिताम् आलक्ष्य चर्चितवन्तौ। चर्चावधौ पश्चिमैशियावर्ति स्थितिषु अपि विचारविनिमयः सञ्जातः। उभाभ्यामपि हिंसा, आतङ्कवादं, सामान्य नागरिकाणां मृत्युम् आलक्ष्य चिन्ताः प्रकटिताः। सहैव उभावपि नेतारौ क्षेत्रे शान्त्यै, सुरक्षायै, स्थिरतायै च मिलित्वा कार्याचरणाय सहमतिं प्रकटितवन्तौ। प्रधानमन्त्रिणः नरेंद्र मोदिनः नाम्नि इतोपि एका उपलब्धिः अभवत्। प्रधानमन्त्री मोदी विश्वस्मिन् प्रथमः एतादृशः नेता संवृत्तः यस्य यूट्यूब वाहिन्यां 2 कोट्यधिकाः सब्स्क्राइबर्स् इति अनुसरणकर्तारः सन्ति। एतस्मिन् विषये सः विश्वस्य अन्य नेतॄणाम् अपेक्षया अत्यन्तम् अग्रस्थानम् अवाप्तवान्। प्रधानमन्त्रिणः यूट्यूब वाहिनी नरेंद्र मोदी इति नाम्ना अस्ति। तस्य यूट्यूब वाहिन्यां चलचित्राणाम् अवलोकनसंख्या 450 कोटिपरिमिता अंकिता जाता। गतवर्षस्य फेब्रुवरी मासं यावत् एव प्रधानमन्त्रिणः अनुसरणकर्तारः
1,00,00,000 अधिकाः आसन्। एवं हि प्रधानमन्त्री नरेन्द्र मोदी यूट्यूब इत्यत्र 2,00,00,000 संख्याकान् अनुसरणकर्तॄन् अवाप्य प्रथमः वैश्विकनेता संवृत्तः इति भाजपादलाध्यक्षः JP नड्डा संसूचितवान्। हमें खुशी है आपको ये बताते हुए सोशल मीडिया की दृष्टि से कि हमारे प्रधानमंत्री मोदी जी आज सबसे बड़े दुनिया में वर्ल्ड लीडर में जो यूट्यूब चैनल जो है वो 2 करोड़ सब्सक्राइबर्स को क्रॉस कर गया है। ये हमारे मोदी जी का है। प्रधानमंत्री नरेन्द्र मोदी गतदिने नवदिल्ली स्थिते भारत मण्डपम् इत्यत्र आयोजिते वीर बाल दिवस कार्यक्रमे सम्मिलितः अभवत्। एषः दिवसः गुरोः श्री गोविंद सिंह वर्यस्य साहबजादे अर्थात् पुत्रयोः बाबा जोरावर सिंह वर्यस्य अथ बाबा फतेह सिंह वर्यस्य बलिदान दिवसरूपेण अभिज्ञायते। तदा काले दिल्ल्यां मुगलप्रशासकस्य औरंगजेब इत्यस्य शासनम् आसीत्। तदीयां क्रूरतां भारतीय संस्कृतौ जायमानान् प्रहारान् प्रति द्वाभ्यां निर्भीकबालाभ्याम् अदम्य साहसः दृढता च प्रदर्शिता आसीत्। प्रधानमन्त्रिणः नरेन्द्र मोदिनः संकल्पानुसारं विगतवर्षात् एतद् दिनाचरणम् आरब्धम् अभवत्। अधुना अतुलनीय बलिदानाय साहस प्रदर्शनाय वीरतायै च राष्ट्रियस्तरे सर्वैः अपि देशवासिभिः दिसम्बर मासिकः 26 दिनाङ्कः स्मर्यते। वीर बाल दिवस भारतीयता की रक्षा के लिए कुछ भी कर गुजरने के संकल्प का प्रतीक है। ये दिन हमें याद दिलाता है कि शौर्य की पराकाष्ठा के समय कम आयु मायने नहीं रखती। ये उस महान विरासत का पर्व है जहां गुरु कहते थे, सूरा सो पहचानिए, सूरा सो पहचानिए, जो लड़ाई दिन के है, पुरजा पुरजा कट मरे, कभू ना छाड़े खेत। प्रधानमन्त्री अत्रावसरे यूनां पथसञ्चलनाय हरितध्वजं प्रदर्शितवान्। सः उक्तवान् यत् यावत् देशेन स्वरिक्थस्य विस्मरणं कृतं तावत् विश्वेन अस्य प्राथमिकता नैव स्वीकृता। परम् अधुना कालः परिवर्तमानः अस्ति। विश्वं च भारतं प्रति आशान्वितम् अस्ति। 21 शताब्दकाले निर्मीयमाणाय भारताय अमरबलिदानं प्रेरणारूपम् अस्ति इति। तेलंगाना राज्यस्य नवनिर्वाचितः मुख्यमंत्री रेवंत रेड्डी प्रधानमन्त्रिणं नरेन्द्र मोदिनम् अमिलत्। अत्रावसरे तेलंगाना राज्यस्य उपमुख्यमंत्री भट्टी विक्रमार्क मल्लुः अपि उपस्थितः आसीत्। ज्ञातमेव अस्ति यत् अनतिचिरं तेलंगाना विधानसभा निर्वाचनेषु कांग्रेस दलेन बहुमतम् अवाप्य स्वीय प्रशासनं निर्मितम् आसीत्। स्वदेशे निर्मितः INS इम्फाल् इत्याख्यः विध्वंसकः युद्धपोतः गतदिने भारतीय नौसेनायां समावेशितं गतः। एषः कार्यक्रमः मुम्बई स्थिते नेवल डॉकयार्ड इत्यत्र आयोजितं गतः। अत्रान्तरे उपस्थितः रक्षामन्त्री राजनाथ सिंहः उक्तवान् यत् INS इम्फाल् इत्येतस्य युद्धपोतस्य भारतीय नौसेनायां समावेशनं रक्षाक्षेत्रे भारतस्य आत्मनिर्भरतां द्योतयति। एषः पदक्रमः राष्ट्रियसुरक्षां प्रति नौसेनायाः प्रतिबद्धताम्, एतस्य निर्माणे च सम्मिलितानां समेषामपि हितधारकाणां श्रमं समर्पणं च ख्यापयति। रेल विभागे भूमिस्थाने आजीविका प्रदान प्रकरणे प्रवर्तन निदेशालयः अद्य बिहारस्य पूर्व मुख्यमन्त्रिणं लालू प्रसाद यादवं समाहूतवान् अस्ति। धनाशोधन निरोधाधिनियमस्य अन्तर्गतं तदीयं वक्तव्यं पञ्जीकर्तुं प्रवर्तन निदेशालयेन लालू प्रसाद यादवः समाहूतः अस्ति इति अवधेयम्।
भारतीय नौसेनायाः प्रमुखः एडमिरल् आर् हरिकुमारः कथितवान् यत् INS इम्फाल् इति युद्धपोतः न केवलं समुद्रे एव प्रत्युत ततः उत्पन्नाः भौतिकसमस्याः अपि उन्मूलयिष्यति। इतोपि अधिकं महत्त्वपूर्णमस्ति यत् उक्तः युद्धपोतः एकीकृतस्य भारतस्य शक्तिप्रदर्शनस्य माध्यमत्वेन अपि भविष्यति। मिचोंग इत्याख्येन चक्रवातेन तमिलनाडुराज्यस्य दक्षिणवर्ति क्षेत्रं महद्दुष्प्रभावितं जातमस्ति। तत्र दुरापन्नायां भीषणजलौघस्थितौ केन्द्रप्रशासनेन सजवं दृष्टिः सन्धार्यते। केन्द्रीयवित्तमन्त्रिपदासीना निर्मला सीतारमणः स्थितिं समीक्षितुं तमिलनाडुराज्यं गता अस्ति। तत्र निर्मला सीतारमणवर्या जनपदप्रशासनेन समं समीक्षोपवेशनं कृतवती। अत्रान्तरे सा थूथुकुडी स्थले जलौघ दुष्प्रभावितस्य कुरिञ्जी नगरस्य यात्रां कृतवती। अवधेयं यत् राज्ये जलौघस्थितिं सन्धार्य केन्द्रप्रशासनेन 900 कोटिमूल्यात्मकराशिः पूर्वमेव राज्याय प्रदत्तः आसीत्। विदेशमन्त्री डॉक्टर एस जयशंकरः 5 दिनात्मिकीं यात्राम् उद्दिश्य रूसदेशं गतः अस्ति। यात्रायाः द्वितीये अर्थात् गतदिने मॉस्को नगरे सः भारतीयं समुदायं सम्बोधितवान्। स्वीये सम्बोधने सः भारतरूसयोः मध्यगतेषु समेधमानेषु आर्थिकसम्बन्धेषु उक्तवान्। सममेव विदेशमन्त्री कथितवान् यत् सः रूसदेशाय भारतात् निर्यातवर्धनमपि कामयति। भारत दक्षिणाफ्रीका दलयोः मध्ये सेञ्चुरियन् क्रीडाङ्गणे अनुवर्तमानायाः प्रथम क्रिकेट् निकषस्पर्धायाः अद्य द्वितीयं दिनम् अस्ति, यत्र भारतम् 8,200 धावनाङ्कैः अग्रे क्रीडिष्यति। प्रतियोगितायाः प्रथमे दिने 49 क्षेपचक्रेषु एव भारतस्य 8 क्रीडकाः क्रीडातः बहिः भूताः आसन्। एतद्वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।